इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः परमानन्द झा प्रथमं मुख्य वार्ताः गृहमन्त्री अमितशाहो ब्रूते यत् प्रशासनं कोविड उनविंशति महामारीतः समुत्पन्नं समाह्वानं सफलतया सम्मुखीकर्तुं प्रतिबद्धमस्ति। केन्द्रीय स्वास्थ्य मन्त्रिणा डॉ हर्षवर्धनेन नवदिल्लीस्थे सरदार पटेल कोरोना चिकित्सा केन्द्रे भारत तिब्बत सीमारक्षिबलानां सेवाभावः प्रशंसितः। वित्तमन्त्री निर्मला सीतारामन नातिचिरं समुद्घोषितस्य आत्मनिर्भर भारताख्यस्य व्यापकार्थिक पुटकस्य क्रियान्वयनं समीक्षितवती। अपि च असम प्रदेश मुख्यमंत्री सर्वानंद सोनोवाल राज्ये जलाप्लावजन्यां स्थितिं सविस्तरं समीक्षत। इदानीं वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमितशाहो ब्रूते यत् प्रशासनं कोविड उनविंशति महामारीतः समुत्पन्नं समाह्वानं ससाफल्यं सम्मुखीकर्तुं प्रतिबद्धमस्ति। सः अब्रवीत् यत् प्रधानमन्त्रिणः श्रीनरेन्द्रमोदिनो नेतृत्वे जनानां सहभागेन कोरोनां विरुध्य संघर्षः अनुवर्तते। हरियाणायां गुरुग्रामे गतदिवसे केन्द्रीय सशस्त्रारक्षिबलानां राष्ट्रव्यापि वृक्षारोपणाभियानस्य शुभारम्भमाचरता गृहमन्त्रिणा निगदितं यत् जगति अत्यन्तं विकसितेषु राष्ट्रेषु कोरोना कारणात् स्वास्थ्यसेवाः शिथिलिताः। अस्यां स्थितौ सातिशयं घनजनसंख्यान्वितं भारतं कथमिव कोरोनां विरुध्य सफलतया अभियुध्यमानमस्तीति अशेषमपि विश्वं देशमिमं सम्प्रति सकौतुकं पश्यति। श्रीशाहेन जनाः प्राकृतिक संसाधनानां शोषणं विधाय सदुपयोगार्थं समाहूताः। केन्द्रीय स्वास्थ्य मन्त्रिणा डॉ हर्षवर्धनेन नवदिल्लीस्थे सद्यो निर्मिते सरदार पटेल कोरोना चिकित्सा केन्द्रे भारत तिब्बत सीमारक्षिबलानां सेवाभावः प्रशंसितः। दिल्ल्याः छत्तरपुरस्थे अस्मिन् कोरोनोपचार केन्द्रे गतदिवसे यात्रां विधाय तत्र स्वास्थ्यमन्त्रिणा स्थितेः समीक्षा विहिता। तेन तत्रत्यं पाकागारं भाण्डागारं चापि निरीक्षिते। केन्द्रेऽस्मिन् रोगिणां रोगप्रतिरोधि क्षमतायाः अभिवृद्धये आयुर्वेदिक्याः प्राकृतिक्याश्च चिकित्सापद्धतेरपि आश्रयणं विधीयते। श्रीहर्षवर्धनेन अवसरेऽस्मिन् स्वयं रोगसंक्रमणात् विमुक्तेरनन्तरं रोगिभ्यः स्वीय सेवां प्रयच्छन्तः जनाः सातिशयं प्रशंसिताः। अत्रान्तरे देशे कोविड उनविंशति महामारीतो मुक्तिमाप्तवतां जनानां प्रतिशतता 63 प्राया संवृत्तास्ति। स्वास्थ्यमन्त्रालयेन विज्ञाप्यते यत् केन्द्रस्य राज्यप्रशासनानां च समन्वित प्रयासैः कोरोनातो मुक्तानां जनानां संख्या अनुदिनं प्रवर्धते। विगते अहोरात्रे 29,000+ जनाः स्वस्थताङ्गताः। अपरतः देशे परीक्षण प्रयोगशालानां संख्यापि निरन्तरं प्रवर्धते। वित्तमन्त्री निर्मला सीतारामन नातिचिरं समुद्घोषितस्य आत्मनिर्भर भारताख्यस्य व्यापकार्थिक पुटकस्य क्रियान्वितिं ह्यः समीक्षितवती। समीक्षोपवेशने निर्णीतं यत् 200 कोटि रूप्यक पर्यन्त मूल्यकस्य विक्रयस्य कृते वैश्विक निविदाः नैवामन्त्रयिष्यन्ते। कार्यानुबन्ध गृहीतॄणां कृते अंशतः शैथिल्यं घोषयन्त्या वित्तमन्त्रिणा प्रोक्तं यत् रेलपथ भूमार्ग परिवहन राजमार्ग मन्त्रालय केन्द्रीय लोक विनिर्माण विभाग सदृशानि केन्द्रीयाधिकरणानि अनुबन्धित कार्याणां परिसमाप्तये भूयोऽपि 6 मासानां समयावधिं वर्धयितुं शक्ष्यन्ति। असम प्रदेश मुख्यमंत्री सर्वानंद सोनोवाल राज्ये जलाप्लावजन्यां स्थितिं गतदिवसे सविस्तरं समीक्षत। तेन विधायकाः जलाप्लावित क्षेत्रेषु यात्रां विधाय कार्याणि निरीक्षितुं निर्दिष्टाः। इति वार्ताः।